ॐ सहस्रदलपद्मस्था कर्णिकावासिनीं परां शरत्पावर्णकोटीं तु प्रभामुष्टिकरां परां स्वतेजसा प्रज्वलन्तीं सुखदृश्यां मनोहरां प्रतप्तकाञ्चननिभशोभां मूर्तिमतीं सदीं रत्नभूषणभूषाढ्यां शोभितां पीतवाससा ईषद्धास्य प्रसन्नास्यां शश्वतसुस्थिरयौवनां सर्वसम्पत्प्रधात्रीं च महालक्ष्मीं भजे शुभाम्। ॐ सहस्रदलपद्मस्था कर्णिकावासिनीं परां शरत्पावर्णकोटीं तु प्रभामुष्टिकरां परां स्वतेजसा प्रज्वलन्तीं सुखदृश्यां मनोहरां प्रतप्तकाञ्चननिभशोभां मूर्तिमतीं सदीं रत्नभूषणभूषाढ्यां शोभितां पीतवाससा ईषद्धास्य प्रसन्नास्यां शश्वतसुस्थिरयौवनां सर्वसम्पत्प्रधात्रीं च महालक्ष्मीं भजे शुभाम्। ॐ सहस्रदलपद्मस्था कर्णिकावासिनीं परां शरत्पावर्णकोटीं तु प्रभामुष्टिकरां परां स्वतेजसा प्रज्वलन्तीं सुखदृश्यां मनोहरां प्रतप्तकाञ्चननिभशोभां मूर्तिमतीं सदीं रत्नभूषणभूषाढ्यां शोभितां पीतवाससा ईषद्धास्य प्रसन्नास्यां शश्वतसुस्थिरयौवनां सर्वसम्पत्प्रधात्रीं च महालक्ष्मीं भजे शुभाम्। ॐ सहस्रदलपद्मस्था कर्णिकावासिनीं परां शरत्पावर्णकोटीं तु प्रभामुष्टिकरां परां स्वतेजसा प्रज्वलन्तीं सुखदृश्यां मनोहरां प्रतप्तकाञ्चननिभशोभां मूर्तिमतीं सदीं रत्नभूषणभूषाढ्यां शोभितां पीतवाससा ईषद्धास्य प्रसन्नास्यां शश्वतसुस्थिरयौवनां सर्वसम्पत्प्रधात्रीं च महालक्ष्मीं भजे शुभाम्। ॐ सहस्रदलपद्मस्था कर्णिकावासिनीं परां शरत्पावर्णकोटीं तु प्रभामुष्टिकरां परां स्वतेजसा प्रज्वलन्तीं सुखदृश्यां मनोहरां प्रतप्तकाञ्चननिभशोभां मूर्तिमतीं सदीं रत्नभूषणभूषाढ्यां शोभितां पीतवाससा ईषद्धास्य प्रसन्नास्यां शश्वतसुस्थिरयौवनां सर्वसम्पत्प्रधात्रीं च महालक्ष्मीं भजे शुभाम्। ॐ सहस्रदलपद्मस्था कर्णिकावासिनीं परां शरत्पावर्णकोटीं तु प्रभामुष्टिकरां परां स्वतेजसा प्रज्वलन्तीं सुखदृश्यां मनोहरां प्रतप्तकाञ्चननिभशोभां मूर्तिमतीं सदीं रत्नभूषणभूषाढ्यां शोभितां पीतवाससा ईषद्धास्य प्रसन्नास्यां शश्वतसुस्थिरयौवनां सर्वसम्पत्प्रधात्रीं च महालक्ष्मीं भजे शुभाम्। ॐ सहस्रदलपद्मस्था कर्णिकावासिनीं परां शरत्पावर्णकोटीं तु प्रभामुष्टिकरां परां स्वतेजसा प्रज्वलन्तीं सुखदृश्यां मनोहरां प्रतप्तकाञ्चननिभशोभां मूर्तिमतीं सदीं रत्नभूषणभूषाढ्यां शोभितां पीतवाससा ईषद्धास्य प्रसन्नास्यां शश्वतसुस्थिरयौवनां सर्वसम्पत्प्रधात्रीं च महालक्ष्मीं भजे शुभाम्। ॐ सहस्रदलपद्मस्था कर्णिकावासिनीं परां शरत्पावर्णकोटीं तु प्रभामुष्टिकरां परां स्वतेजसा प्रज्वलन्तीं सुखदृश्यां मनोहरां प्रतप्तकाञ्चननिभशोभां मूर्तिमतीं सदीं रत्नभूषणभूषाढ्यां शोभितां पीतवाससा ईषद्धास्य प्रसन्नास्यां शश्वतसुस्थिरयौवनां सर्वसम्पत्प्रधात्रीं च महालक्ष्मीं भजे शुभाम्। ॐ सहस्रदलपद्मस्था कर्णिकावासिनीं परां शरत्पावर्णकोटीं तु प्रभामुष्टिकरां परां स्वतेजसा प्रज्वलन्तीं सुखदृश्यां मनोहरां प्रतप्तकाञ्चननिभशोभां मूर्तिमतीं सदीं रत्नभूषणभूषाढ्यां शोभितां पीतवाससा ईषद्धास्य प्रसन्नास्यां शश्वतसुस्थिरयौवनां सर्वसम्पत्प्रधात्रीं च महालक्ष्मीं भजे शुभाम्। ॐ सहस्रदलपद्मस्था कर्णिकावासिनीं परां शरत्पावर्णकोटीं तु प्रभामुष्टिकरां परां स्वतेजसा प्रज्वलन्तीं सुखदृश्यां मनोहरां प्रतप्तकाञ्चननिभशोभां मूर्तिमतीं सदीं रत्नभूषणभूषाढ्यां शोभितां पीतवाससा ईषद्धास्य प्रसन्नास्यां शश्वतसुस्थिरयौवनां सर्वसम्पत्प्रधात्रीं च महालक्ष्मीं भजे शुभाम्।
ॐ सहस्रदलपद्मस्था कर्णिकावासिनीं परां शरत्पावर्णकोटीं तु प्रभामुष्टिकरां परां स्वतेजसा प्रज्वलन्तीं सुखदृश्यां मनोहरां प्रतप्तकाञ्चननिभशोभां मूर्तिमतीं सदीं रत्नभूषणभूषाढ्यां शोभितां पीतवाससा ईषद्धास्य प्रसन्नास्यां शश्वतसुस्थिरयौवनां सर्वसम्पत्प्रधात्रीं च महालक्ष्मीं भजे शुभाम्। ॐ सहस्रदलपद्मस्था कर्णिकावासिनीं परां शरत्पावर्णकोटीं तु प्रभामुष्टिकरां परां स्वतेजसा प्रज्वलन्तीं सुखदृश्यां मनोहरां प्रतप्तकाञ्चननिभशोभां मूर्तिमतीं सदीं रत्नभूषणभूषाढ्यां शोभितां पीतवाससा ईषद्धास्य प्रसन्नास्यां शश्वतसुस्थिरयौवनां सर्वसम्पत्प्रधात्रीं च महालक्ष्मीं भजे शुभाम्। ॐ सहस्रदलपद्मस्था कर्णिकावासिनीं परां शरत्पावर्णकोटीं तु प्रभामुष्टिकरां परां स्वतेजसा प्रज्वलन्तीं सुखदृश्यां मनोहरां प्रतप्तकाञ्चननिभशोभां मूर्तिमतीं सदीं रत्नभूषणभूषाढ्यां शोभितां पीतवाससा ईषद्धास्य प्रसन्नास्यां शश्वतसुस्थिरयौवनां सर्वसम्पत्प्रधात्रीं च महालक्ष्मीं भजे शुभाम्। ॐ सहस्रदलपद्मस्था कर्णिकावासिनीं परां शरत्पावर्णकोटीं तु प्रभामुष्टिकरां परां स्वतेजसा प्रज्वलन्तीं सुखदृश्यां मनोहरां प्रतप्तकाञ्चननिभशोभां मूर्तिमतीं सदीं रत्नभूषणभूषाढ्यां शोभितां पीतवाससा ईषद्धास्य प्रसन्नास्यां शश्वतसुस्थिरयौवनां सर्वसम्पत्प्रधात्रीं च महालक्ष्मीं भजे शुभाम्। ॐ सहस्रदलपद्मस्था कर्णिकावासिनीं परां शरत्पावर्णकोटीं तु प्रभामुष्टिकरां परां स्वतेजसा प्रज्वलन्तीं सुखदृश्यां मनोहरां प्रतप्तकाञ्चननिभशोभां मूर्तिमतीं सदीं रत्नभूषणभूषाढ्यां शोभितां पीतवाससा ईषद्धास्य प्रसन्नास्यां शश्वतसुस्थिरयौवनां सर्वसम्पत्प्रधात्रीं च महालक्ष्मीं भजे शुभाम्। ॐ सहस्रदलपद्मस्था कर्णिकावासिनीं परां शरत्पावर्णकोटीं तु प्रभामुष्टिकरां परां स्वतेजसा प्रज्वलन्तीं सुखदृश्यां मनोहरां प्रतप्तकाञ्चननिभशोभां मूर्तिमतीं सदीं रत्नभूषणभूषाढ्यां शोभितां पीतवाससा ईषद्धास्य प्रसन्नास्यां शश्वतसुस्थिरयौवनां सर्वसम्पत्प्रधात्रीं च महालक्ष्मीं भजे शुभाम्। ॐ सहस्रदलपद्मस्था कर्णिकावासिनीं परां शरत्पावर्णकोटीं तु प्रभामुष्टिकरां परां स्वतेजसा प्रज्वलन्तीं सुखदृश्यां मनोहरां प्रतप्तकाञ्चननिभशोभां मूर्तिमतीं सदीं रत्नभूषणभूषाढ्यां शोभितां पीतवाससा ईषद्धास्य प्रसन्नास्यां शश्वतसुस्थिरयौवनां सर्वसम्पत्प्रधात्रीं च महालक्ष्मीं भजे शुभाम्। ॐ सहस्रदलपद्मस्था कर्णिकावासिनीं परां शरत्पावर्णकोटीं तु प्रभामुष्टिकरां परां स्वतेजसा प्रज्वलन्तीं सुखदृश्यां मनोहरां प्रतप्तकाञ्चननिभशोभां मूर्तिमतीं सदीं रत्नभूषणभूषाढ्यां शोभितां पीतवाससा ईषद्धास्य प्रसन्नास्यां शश्वतसुस्थिरयौवनां सर्वसम्पत्प्रधात्रीं च महालक्ष्मीं भजे शुभाम्।